श्री नृसिंह प्रातः स्मरणम्। प्रातः स्मरामि नृहरिं च अनन्तमाद्यं लक्ष्याश्रिताङ्गममलं सुरसङ्घबन्धं यत्पादनिर्गतजलं जलमूर्ध्निधारी श्रीशङ्करेण सततं दुरितापहारी। प्रातः स्मरामि भुवनत्रयपालनाथ स्तम्भं हिरण्यकशिपोः प्रविदारणाय भेत्वा नखैर्जनि येन तमार्तबन्धुं प्रह्लादरक्षणपरं करुणैकसिन्धुं। प्रातः स्मरामि फणिराजफणातपत्रं पीताम्बरं त्रिनयनं कृतसच्चरित्रं चक्रं च शङ्ख ममलाब्जदादधानं दौर्भिः सुवर्णमणिभूषणराजमानं। प्रातः स्मरामि सितकण्ठमपापशीलं क्षीरब्धिमध्यनिलयं हृतशत्रुजालं ब्रह्मात्मजादि मुनिभिः स्तुतमुग्ररूपं नारायणं मुररिपुं विविधस्वरूपं। प्रातः स्मरामि धृतदैत्यवरान्त्रमालं दीर्घस्वरप्रचकितारिवलोकजालं घोरास्य लोलरसनं हरिमाप्तकामं श्वासानिलक्षुभितवारिनिधिप्रकामं। यः श्लोकपञ्चकमिदं प्रातर्नित्यं पठेन्नरः तस्मै नरहरिः सर्वं मनोभीष्टं प्रयच्छति। इति श्री नृसिंह प्रातः स्मरणं सम्पूर्णम्।